ಶ್ರೀಕೃಷ್ಣಪರಬ್ರಹ್ಮಣೇ ನಮಃ. ಅರುಣಾಯ ನಮಃ, ಅಚಲಾಯ ನಮಃ, ರಮಣಾಯ ನಮಃ, రామకృష్ణాయ నమః, శ్రీదత్త గురుభ్యో నమః. నారాయణీయంలోని 40వ దశకం పూతన సంహారం మొత్తం శ్లోకాలు చెప్పుకుందాం. తదను నందమమంద శుభాస్పదం నృపపురీం కరదానకృతే గతం సమవలోక్య జగాధ భవత్పిత విదిత కంస సహాయ జనోద్యమా ऐसखे तव बालक जन्म मां सुखयतेऽद्य निजात्मज जन्मवत् इति भवत्पितृताम्रजनायके समधिरोष ससंसतमादरात् इह च सन्त्यनिमित्तसतानि ते कटकसीम्नि ततो लघुगम्यताम् इति च तद्वचसा व्रजनायको भवदपायभियादृतमाययो अवसरे खलु तत्र च काचन व्रजपदे मधुराकृतिरङ्गना तरलषट्पदलालितकुन्तल कपटपोतकते निकटङ्गता सपदि साहृतबालकचेतन निशिचरान्वयजा किल पूतना व्रजवधूष्विहकेयमिति क्षणं विमृशति शुभवन्तमुपाददे ललितभावविलासहृतात्मभिर्युवतिभिः प्रतिरोद्धुमपारिता तन्नमसौ भवनान्तनिषेदुषि प्रददुषि भवते कपटात्मनि समधिरुह्य तदङ्कमसङ्कित स्वमधबालकलोपनरोषिता महदिवाम्रफलं कुचमण्डलं प्रतिचुचूषिधदुर्विषदूषितम् असुभिरेव समं धयति त्वयि तनमसौ स्तनितोपमनिष्वना निरपतर्भयदायि निजं वपुः प्रतिगता प्रविसार्य भुजावुभौ भयदघोषणभीषणविग्रह श्रवणदर्शनमोहितवल्लवे व्रजपदे तदुरस्थखलखेलन न्यनुभवन्तमगृह्णत गोपिका भुवनमङ्गलनामभिरेवते युवतिभिर्बहुधा कृतरक्षणा त्वमयि वातनिकेतननाद माम् अगदयन् कुरु तावकसेवकम्. ಶ್ರೀಕೃಷ್ಣ ಪರಬ್ರಹ್ಮಣೇ ನಮಃ.